अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यं कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात् इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे। वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमे च काय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यङ्कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे। नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता संबीजं वाङ्शक्तिः यङ्कीलकं मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमे च काय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्वत् शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो वभ्रु कृष्णो रौन्द्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते वभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यं कीलकं। मम शनैश्चर कृत पीड़ा परिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौन्द्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यङ्कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु। उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौर्ये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यं कीलकं। मम शनैश्चर कृत पीड़ा परिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महाशौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्वत् शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो वभ्रु कृष्णो रौन्द्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते वभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यङ्कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे सौरे। एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमे च काय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यङ्कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं। वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात् इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। अथ श्री शनिकवचम्। अस्य श्री शनैश्चरकवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यङ्कीलकं। मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय। दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं स मे सौरि प्रसीदतु। केशनीलाञ्जनः प्रख्यं मनचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्वशुद्धबुद्धिप्रदायिने। य एभिर्नामाभिस्तोति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रु कृष्णो रौन्द्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः प्रियतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च।